अथ श्रीसत्यात्मतीर्थश्रीपादविरचिता श्रीसत्यप्रमोदतीर्थस्तुतिः। सत्याभिज्ञकराब्जोत्थान् 50 सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान्। सुधापण्डितनिर्मातॄन् सुधापण्डितपोषकान् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान्। 50 वर्षपर्यन्तं मूलरामपदार्चकान् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान्। व्यासाशाजेतृरामादिमहापचितिभूषितान् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान्। भारतादिमहाशास्त्रपारायणपरायणान् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान्। सुवर्णरजतागारमहादानादितत्परान् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान्। आसेतोरातुषाराद्रेस्तीर्थयात्राविधायकान् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान्। विशीर्णजीर्णबहुलभवनोद्धारकारकान् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान्। नूतनानेकभवनस्थापकान् भुवि सादरम् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान्। दुर्मिळप्राच्यसद्ग्रन्थसङ्ग्राहकधुरन्धरान् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान्। अर्चारहितसारार्चासारार्चनसुदीक्षितान् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान्। विष्णुपञ्चकसत्काष्ठमौनादिव्रतपावनान् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान्। तन्त्रसारोक्तनिःशेषमन्त्रावर्तनवर्तनान् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान्। दुर्वादिमत्तकुम्भीन्द्रकुम्भभेदविशारदान् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान्। महाभारतनिर्णीतिशतावृत्तिसमुद्भवान् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान्। आयुरारोग्यसद्विद्यासम्पत्सन्ततिभाग्यदान् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान्। हीरहाटकतारादिभूषणादिसमर्पकान् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान्। वैराग्यभाग्यान् वैराग्यतर्पितान् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान्। तपसा निर्जिताशेषबाह्याभ्यन्तरशात्रवान् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान्। गुणाचारैकसद्धामकरुणावरुणालयान् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान्। प्रत्येकपदपद्यादिप्रभूतार्थप्रकाशकान् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान्। वाचा प्रसन्नगाम्भीर्ययुतया जनबोधकान् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान्।
तपः पुण्यनिधीन् शान्तिदमादिगुणवारिधीन् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान् श्रीनिवासः श्रीनिवासतीर्थदर्शनतीर्थितान् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान् स्थापकान् जयतीर्थीयविद्यापीठस्य तापसान् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान् सत्यप्रमोदनिधिना सत्यामोदप्रदान्निधीन् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान् स्वरूपोद्धारकृद्वर्यान् सत्स्वरूपोपदेशकान् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान् तीर्थभक्तिसुसम्पूर्णान् तीर्थभक्तिप्रदान् प्रदान् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान् मन्त्रमुद्रादिदानेन विष्णुदीक्षाप्रदायकान् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान् सत्यात्मभिक्षुरचिता स्तुतिर्ज्ञानादिवृद्धिदा पठतां शृण्मतां चैव श्रद्धया गुर्वनुग्रहात् इति श्रीसत्यात्मतीर्थश्रीपादविरचिता श्रीसत्यप्रमोदतीर्थस्तुतिः।